व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पञ्चमाध्यायस्य प्रथमपादस्य विचारः चलति। तत्रापि साम्प्रतं पङ्क्तिविंशति इत्यादि सूत्रस्य विचारः साम्प्रतं वर्तते। अद्यापि तस्मिन् सूत्रे एव वयं विचारं कुर्मः। यतोहि पूर्वदिने एवं भूतः कश्चन विचारः अत्र कृतः आसीत् यद् विंशत्यादयः एते शब्दाः वर्तन्ते ते संख्यावाचिनः सन्ति, संख्येयवाचिनः अपि भवन्ति। यथा 20 गावः इत्यत्र संख्येयवाचित्वम् एतेषां दृश्यते, गवां 20 इत्यादि तेषां संख्यावाचकत्वं दृश्यते। यदा एते संख्येयवाचिनः स्युः तदा एते 20 गुणवाचकाः भवेयुः। तदा एतेषां गुणवाचकानां 20 ये तत्र यानि विशेष्यानि सन्ति तेषां यल्लिङ्गं यद्वचनं तद् 20 स्यात्। यथा शुक्लं वस्त्रं, शुक्ला शाटी, शुक्लः कम्बलः, शुक्लौ कम्बलौ, शुक्लाः कम्बलाः एवं रूपेण वर्तते। तदैव एतेषामपि स्यात्। तत्र भाष्यकारेण समाहितं यद् 20 एते ये शब्दाः सन्ति ते विशेषस्य अनुवर्तनं न कुर्वन्ति। यतोहि तेषां प्राक् शतात् 20 सर्वेपि शब्दाः ये सन्ति ते स्त्रीलिङ्गाः एकवचनान्ताः वर्तन्ते। अतः तेषां तथा स्वरूपं नास्ति। शतशब्दस्यापि नपुंसकत्वम् एकवचनान्तत्वं दृश्यते। अत्र यदा 20 शते शतानि इत्येवं रूपेण यः प्रयोगः दृश्यते तत्र समुदायविवक्षायाम् एकशेषः भवति। यथा तत्र 20 द्वौ समुदायौ, 20 द्वौ समुदायौ, 90 द्वौ समुदायौ, एवं शतस्य द्वौ समुदायौ, बहवः समुदायाः, तदा शते शतानि 20 एवं रूपेण प्रयोगः भवति इति कैयटः तत्र सम्यक्तया तत्र प्रतिपादितवान्। अपि च अन्येपि ये गुणवाचकाः शब्दाः तेपि द्रव्यस्य लिङ्गसङ्ख्ये न अनुवर्तन्ते। यथा गावो धनं, पुत्राः अपत्यम्, इन्द्राग्निदेवता, विश्वे देवता यावन्तस्ते वाशिताम् अनुयन्ति सर्वे ते दक्षिणा समृद्ध्या इति एवं रूपेण तत्र विचारः जाता है। वाशिताम् इत्युक्ते अत्र यह विचारः सञ्जातः तत्र उच्चतां, वाशिताम् उच्चतां यदा एते स्वीकुर्वन्ति तदा तत्र सर्वे ते दक्षिणासमृद्ध्याः यावन्तस्ते वाशिताम् अनुयन्ति अर्थात् स्वकीयं वैशिष्ट्यं ये द्योतयन्ति तो सर्वे ते एवं भूताः गुणवचनाः शब्दाः
दक्षिणा समृद्ध्यार्थात् स्वरीत्या एव ते समृद्ध्याः सन्ति ते लिङ्गवचने नानुवर्तन्ते इति एवं रूपेण तत्र समाधानं भगवता भाष्यकारेण कृतम्। अत्र कश्चन नूतनः विचारः भवति। अथ यत्र अननुवृत्तौ हेतुः शक्यो वक्तुम्, अत्र ये गावो धनम पुत्राः अपत्यम इंद्राग्नि देवता इत्यत्र धनम अपत्यम देवता इत्यादि ये शब्दाः सन्ति ते कथं न अनुवर्तन्ते, तत्र एतेषाम् अत्र अननुवृत्तौ कः हेतुः, सः हेतुः वक्तुं शक्यते वा न वा वक्तुं शक्यते, केवलं सामान्येन प्रसिद्धिरस्ति एवं अथवा कश्चन हेतुरस्ति। भाष्यकारः कथयति बाढं शक्यो वक्तुम्, अर्थात् सः हेतुः वक्तुं शक्यः। कामं तर्हि उच्यताम्, तर्हि स्वेच्छया सः हेतुः भवान् कथ्यताम्, भवता कथ्यताम् सः हेतुः उच्यते। तत्र एवं वर्तते, कदाचित् गुणः प्राधान्येन विवक्षितः भवति, तद्यथा पंच उडुपशतानि तीर्णानि। एवं अत्र उडुपशतानि अत्र पंच उडुपशतानि तीर्णानि पंचबध्रीशतानि तीर्णानि, अत्र गुणः प्राधान्येन विवक्षितः भवति। अश्वैर्युद्धम् असिभिः युद्धम्, अत्र अश्वैर्युद्धम् असिभिर्युद्धम् इत्यत्र न च आशयः युध्यन्ते। अत्र योद्धाः ये सन्ति ते अश्वैः युद्धं कुर्वन्ति, असिभिः युद्धं कुर्वन्ति, असयः अश्वाः वा युद्धं न कुर्वन्ति। अत्र न च असयः युध्यन्ते, असिगुणाः पुरुषाः युध्यन्ते, अर्थात अशिगुणः नाम असिधारिणः ये पुरुषाः योद्धारः ते तत्र योद्धाः ते युद्धं कुर्वन्ति, ये योद्धारः सन्ति। गुणस्तु खलु प्राधान्येन विवक्षितः भवति, अर्थात तेषां युद्धम् असिभिः भवति। अत्र तु गुणस्तु खलु प्राधान्येन विवक्षितः भवति। इह तावत् गावो धनम इत्यत्र कथं धनम एकवचनान्तं वर्तते, गावः बहुवचनान्तं गावः इति अत्र धेनु विवक्षायां तत्र गावः इति शब्दः पुल्लिङ्गः नपुंसक स्त्रीलिङ्गः भवति, धनम् इति नपुंसकलिङ्गं, तर्हि कथम् अत्र वर्तते गावो धनम्? तदा उच्यते धिनोतेः धनम्, धी धातोः अत्र धनम् इति शब्दः निपत्यते। एकः गुणः धनम् इति एकः गुणः स च प्राधान्येन विवक्ष्यते, तत्र एकवचनं भवति। एवं पुत्रः अपत्यं, कथम् अपत्यम्? अपतनात् अपत्यम्, तत्र अपतनं भवति तस्य, अतः अपतनात् अपत्यं पत्यते। एकः गुणः सः प्राधान्येन तस्य विवक्षितः भवति, अतएव अत्र एकवचनमेव वर्तते। एदम् इन्द्राग्निदेवता अत्र वर्तते, इन्द्राग्निदेवते इति स्यात्। कथम् इन्द्राग्निदेवता इति? विश्वे देवाः देवता, तो विश्वे देवा इति बहुवचनम्, अत्र विश्वे देवाः देवताः इति भवेत्। कथं विश्वे देवा देवता इति एकवचनान्तं? तदा उच्यते दिवेश्वर्यकर्मणो देवः, तो दिवेः ऐश्वर्यकर्मणः, दिवेः ऐश्वर्यकर्मणः देवः वर्तते, तस्मात् स्वार्थे अत्र तल् प्रत्ययः। एक गुणः सा प्राधान्येन तस्य देवेश्वर कर्म तत्र कर्मकः यः गुणः स तस्य तत्र विवक्षितः भवति प्राधान्येन, अतः अत्र एकवचनं वर्तते देवता। अत्र यः देव एव देवता, स्वार्थे तल् प्रत्ययः वर्तते। यावन्तस्ते तां वाशितम् अनुयन्ति सर्वे ते दक्षिणा समृद्ध्या इति, यथा पूर्वमुक्तम् वाशिताम् उच्चतां प्राधान्यताम् अनुयन्ति प्राप्नुयन्ति सर्वे ते दक्षिणा समृद्ध्याः, ते तेन दक्षिणा माने प्राधान्येन सत्यते समर्पिताः भवन्ति।
एवं अत्र दक्षतेः वृद्धिकर्मणः दक्षिणाः दक्षिणाः समृद्धाः समृद्धे समृद्ध्या समृद्धाः वर्तन्ते दक्षतेः वृद्धिकर्मणः दक्षिणा दक्षधातोः तत्र वृद्ध्यर्थे अत्र दक्षिणा इति शब्दः भवति अर्थात् तेन तस्मिन् विषये ते समृद्धाः वर्तन्ते सर्वे ते दक्षिणाः समृद्ध्याः वर्तन्ते एकगुणः साप्राधान्येन तेषां विवक्षितः तस्य गुणस्य एकत्वात् तत्र सर्वत्र एकवचनं भवति विंशत्यादिश्चापि एकः गुणः सः प्राधान्येन विवक्षितः अतः विंशत्यादिषु एकवचनं भविष्यति न तु द्विवचनं बहुवचनं वा अत्र एतस्य भाष्यग्रन्थस्य विषये सम्यक् विवेचनं तावत् प्रदीपकारस्य उद्योतकारस्य वर्तते यच्च अतीव आवश्यकं विवेचनम् अस्ति अतः तद्विवेचनमपि कथयामि उडुपशतानि इति प्रतीकमादाय कैयटः कथयति अत्र संख्यालक्षणस्य गुणस्य तरणे प्राधान्यं विवक्षितम् उडुपशतानि तीर्णानि तो अत्र संख्यालक्षणस्य अर्थात् पंच उडुपशतानि इति संख्यया लक्ष्यते इति संख्यालक्षणः संख्यया ज्ञातः तो संख्यालक्षणस्य गुणस्य तरणे प्राधान्यं वर्तते अतएव तीर्णानि इति तत्र उक्तं वर्तते तो तीर्णानि इति कर्तरिनिष्ठा विधानात् अत्र स्त्रीप्रणतरणयोः धातोः अत्र ता प्रत्ययः वर्तमानकाले कर्तरि ता प्रत्ययः विहितः वर्तते तेन तीर्णः इति रूपं बहुवचने तत् तीर्णानि तत्र तु संख्येयानाम् उडुपानां प्लवने कर्तृत्वम् तत्र संख्येयानाम् उडुपानाम् अत्र प्लवने कर्तृत्वं वर्तते अथवा उडुपानां करणानामेव कर्तृत्वविवक्षायाम् इदाहुरणम् यद्यपि तरणे तत्र उडुपाः साधनं भवन्ति अतः तेषां करणत्वेन विवक्षा वर्तते अतः उडुपानां करणानां तदा तत्र करणानां कर्तृत्वविवक्षा यदा भवति तदा एतद् उदाहरणं जायते एवम् अपि अश्वैर्युद्धं भवति अश्वाः असयश्च अधिकरणत्वात् करणत्वाच्च तत्र अश्वाः अधिकरणत्वात् विवक्षिताः असयश्च करणत्वात् विवक्षिताः अतः अश्वाः असयश्च क्रमशः अधिकरणत्वात् करणत्वात् चोपकारित्वात् गुणाः अपि सन्तः प्रहारे प्राधान्येन विवक्षिताः अतः अत्रापि कर्तरि तृतीया विधानं वर्तते अश्वैर् इत्यत्रापि कर्तरि तृतीया असिवि इत्यत्रापि कर्तरि तृतीया वर्तते धिनोतेर्धनमिति विषये कैयटः प्रतिपादयति समुदायस्य प्रीतिहेतुत्वात् धनत्वम् गो समुदायस्य प्रीतिहेतुत्वात् तद्धनं भवति अर्थात् अत्र गो समृद्धिः एव तत्र ऐश्वर्यस्य सूचिका भवति अतः तद्धनं कथ्यते गावः धनम् अर्थात् गो समुदायः अस्माकं धनम् अस्माकं तत्र अतीव श्रेष्ठं धनं वर्तते श्रेष्ठम् अस्माकम् ऐश्वर्यं वर्तते इति कृत्वा तस्य कथने वर्तते तात्पर्यम् न तु एकस्य गोपिण्डस्य धनम् अत्र एकस्य गोपिण्डस्य अत्र धनम् इति कथनं नास्ति एकं गोभिर्विशेष्यते अत्र धननिष्ठं यत् एकत्वं तत्र गोभिर्विशेष्यते आश्रित संख्या विशेषाश्च गोपिण्डाः धनमिति विशेषन्तः समुदायस्य प्रीतिहेतुत्वं प्रत्यायन्ति यतो हि समुदायः प्रीति हेतुः भवति तो गावोपि धनसंख्यां न अनुवर्तन्ते गौर्धनम् इत्युक्ते विवक्षितार्थ अनवगमात् अर्थात् तत्र गोपिण्डाः धनं विशेषन्तः समुदायस्य प्रीतिहेतुत्वं न प्रत्यायन्ति गावोपि धनसंख्यां न अनुवर्तन्ते
गौर्धनम इत्युक्ते विवक्षितार्थस्य अनवगमात्। अतः गाव इति धनम् अत्र बहुवचनान्तमेव धनत्वेन तस्य ऐश्वर्यस्य सूचकं भवति। एवं अपत्य विषयेपि तत्र उक्तम् अस्ति पुत्रा अपत्यमिति अपतनात् अपत्यम् एव गुणस्य प्राधान्येन विवक्षितः। एतद्विषये कैयटः समादधाति बहूनां च अपतन हेतुत्वम्। बहूनां च अपतन हेतु न तु एकैकस्य। बहूनां समुदायस्य विवक्षितत्वात् तत्र अपतनत्वं तथा भवितुमर्हति। सर्वेषां पतनं न भवितुमर्हति। एकैकस्य तु पतनमपि भवितुमर्हति। अतः एकस्य विषये तथा नास्ति। न तु एकैकस्य तथा चोदते वरम पुत्रत्वं न त्वेकपुत्रताम् इति कथितं वर्तते। अपुत्रत्वम् उचितं किन्तु एकपुत्रत्वम् उचितं नास्ति इति लोकश्रेयत्वात् लिंगस्य अपत्य शब्दः नपुंसकलिंगः एव प्रयुज्यते। यतो हि लोके अपत्य शब्दः नपुंसकत्वेन विवक्षितः वर्तते सर्वत्र। प्रत्येकं तु अपतन हेतुत्वे विवक्षिते पुत्रा अपत्यानि बहुवचनं भवत्येव किन्तु अपत्यानि इत्येव भवति। कदा? यदा प्रत्येकम् अपत्य हेतवः भवन्ति। प्रत्येकं पुत्राः यदा अपत्य हेतवः भवन्ति अपत्य हेतुत्वेन विवक्षिताः भवन्ति तत्र पुत्राः अपत्यानि इति बहुवचनम् अपि भवति इति कैयटस्य प्रतिपादनम्। इंद्राग्नि देवता इति विषये संघस्य देवतात्वम् एकं हविः प्रति संघस्य समुदायस्य तत्र एकं हविः प्रति समुदायस्य देवतात्वं वर्तते। अत्र हविषः यद् उद्देश्यं तद् देवता भवति। अतः अत्र हविष प्रति देवतात्वम् एकमेव वर्तते। अतएव अत्र द्विवचनाभावः वर्तते। देवते इत्युच्यमाने प्रत्येकं देवतात्वं प्रतीयेत। अत्र सम्मिलितस्य देवतात्वम्। अत्र हविरुद्देश्यम् इंद्राग्नि इत्युभे भवतः क्षम्यताम् इत्युभे भवतः। अतः ततश्च विकल्पेन देवता कार्यं स्यात्। यथा खादिरे बध्नाति पलाशे बध्नाति बध्नातौ एकर्तत्वात् अधिकरण विकल्पः। तो बध्नातौ एकत्वम् अर्थः वर्तते एकार्थत्वं वर्तते किन्तु अधिकरण विकल्पः। खादिरे वा बध्नाति पलाशे वा बध्नाति। खादिरे स्तंभे पलाशे वा स्तंभे बध्नाति इत्यर्थः। अत्र यद् भाष्यग्रन्थः वर्तते सर्वे ते दक्षिणा समृद्ध्या इत्यस्य किं तात्पर्यम्? अत्र एतत् तात्पर्यं वदति कैयटः। अत्रापि समुदायस्य दक्षिणात्वम् एकवचनं। समुदायस्य दक्षिणात्वं वर्तते। दक्षिणा इति बहुवचने तु दाने विकल्पः स्यात्। बहुवचने तु विकल्पः स्यात् दाने। अत एव अत्र सर्वे ते दक्षिणा इति कथितं वर्तते। अग्रे यद् विंशत्यादिशि चापि एको गुणः सा प्राधान्येन विषयतस्य एकत्वात् एकवचनं भविष्यति इति भाष्य पंक्तिं व्याचक्षाणः कैयटः कथयति। 20 संख्याः समुदित द्रव्य समवायिनी। अत्र 20 संख्या या वर्तते समुदित द्रव्य समवायिनी अर्थात सा संख्या समुदित द्रव्येषु समवाय संबंधेन वर्तते। समुदित द्रव्यम वर्तते 20 संख्या गुणः। तो गुणेषु गुणः समवायेन वर्तते। अतएव अत्र उक्तं 20 संख्या समुदित द्रव्य समवायिनी न तु प्रत्येकं शुक्लादिवत् परिसमाप्ता इति। द्रव्यगते लिंग संख्ये नानुवर्तते। द्रव्यगते लिंग संख्ये अत्र नानुवर्तते। तस्य अनुवर्तनं न भवति। पंचादयस्तु नित्यं संख्ये वचनाः सन्ति। एकाधिक संख्या संख्ये आदष्टा संख्या संख्ये 10 पर्यन्तं संख्यावाचकः शब्दः संख्ये वर्तन्ते। तो पंचादयः नित्यं पंचादयस्तु नित्यं संख्ये वचनाः वर्तन्ते।
इति संख्येय लिंग संख्यानुधायिनः ते भवन्ति किन्तु विंशत्यादयः तथा न भवन्ति इत्यर्थः। एवं कैयटस्य व्याख्यानं वर्तते। अत्र शोभनं व्याख्यानं नागेशभट्टस्य वर्तते। अतः नागेशग्रन्थोऽपि अवलोकनीयः। यत्र सम्यक्तया विचारः वर्तते सः एव अंशः अस्माभिः अत्र विचार्यते। पूर्वं यत् कथनं वर्तते कैयटस्य यत् ऊर्ध्वानां करणानां कर्तृत्वविवक्षायाम् इदम् उदाहरणम् इति उक्तमासीत्। अत्र कर्तरिनिष्ठा वर्तते। कर्तृत्वविवक्षायाम् इदम् उदाहरणम्। कर्तरिनिष्ठा विधानात् तीर्णानि इति कर्तरिनिष्ठा विधानात् इति विषये अत्र वदति। उडुपशतानि इत्यत्र षष्ठी तत्पुरुषः, उडुपानां शतानि इति उडुपशतानि, एवं तत्र षष्ठी तत्पुरुष समासः। प्लवनार्थस्य तरतेः अकर्मकत्वात् इति भावः। अकर्मकत्वात् कर्मणि तत्र प्रत्ययः न भवितुमर्हति। करणे चक्ता प्रत्यय भवति नहीं, अतः तत्रोक्ता प्रत्ययः कर्तरि भवति। करणे च तेषां कर्तृत्वात् प्राधान्यं भवति। ननु तेषां करणमेव कथं कर्तृत्वम् इति चेत् न यदा स्वत एव तानि जलानि प्लवन्ते तदा उदाहरणत्वम् इत्याशयात् इति कथनीयं वर्तते। अश्वैः असिभिः इत्यत्र कर्तरि तृतीया वर्तते। कर्तृन्तरानुपादानात् क्रियायाः नियमेन कर्त्राकांक्षत्वाच्च तेषामेव कर्तृत्व प्रतीते। तेषां नाम अश्वानाम् असीनां च कर्तृत्व प्रतीतिः भवति। एवम् अग्रे यत् कैयटस्य कथनं वर्तते, धिनोतेर्धनं समुदायस्य प्रीतिहेतुत्वात् धनत्वं न तु एकस्य गोपिण्डस्य एवं रूपेण यत् प्रतिपादयन् तद्विषये वदति। अयं भावः यस्य धर्मस्य धर्मिणः सह अभेदः प्रतिपाद्यते। यस्य धर्मस्य धर्मिणः सह अभेदः प्रतिपाद्यते सचेतेषु प्रत्येकं परिसमाप्तः तदा तस्यापि धर्मिवदेव भिन्नत्वात् द्विवचनादि भवन्ति। यथा शुक्लः पटः, शुक्लौ पटौ, शुक्लाः पटाः एव रूपेण भवति। अत्र शुक्ल शब्दः शुक्लत्वधर्मः धर्मिणां वस्त्रेण सह अभेदः प्रतिपाद्यते। अतः अत्र प्रत्येकं पटेषु अत्र प्रत्येकं तत्र शुक्लस्य परिसमाप्तिः दृश्यते। अतः अत्र धर्मविवदेव भिन्नत्वात् तत्र द्विवचनत्वम् अत्र भवति। अतः शुक्लः पटः, शुक्लौ पटौ, शुक्लाः पटः इति भवति। किन्तु तथा अत्र विंशत्यादिषु नास्ति। धनविषयेपि तथा नास्ति। न चैवं प्रकृते धनाकारे भेदाभावात् बहुवचन अप्रसंगः। धनाकारे तत्र भेदाभावः, अतः बहुवचनम् अत्र न भवति। धनमेकं प्रीतिहेतुत्वात् एकं समुदाय पर्याप्तम् इत्यर्थः। एक रूप प्रीति हेतुत्वस्य प्रतिपिपादयिषित्वात् अत्र धनम् इति एक वचनं वर्तते। अग्रे यद् भाष्यग्रन्थः वर्तते स च प्राधान्येन विवक्षितः। अत्र यावन्तैस्तवाशितम् अनुयान्ति सर्वे ते दक्षिणा समृद्ध्या इति दक्षते वृद्धिकर्मणः दक्षिणा एको सगुणः स प्राधान्य विशिष्टस्य एकत्वात् एक वचनं भविष्यति इति यः भाष्यग्रन्थः वर्तते तस्य भाष्यग्रन्थ विषये अत्र नागेशः कथयति। एतदेव च अस्य प्राधान्यं यत्तद्गत संख्यावत्वेनैव ततः तदाश्रय द्रव्य प्रतीतिः भवति। केवल धर्म प्रतीतिस्तु न एतेभ्यः कदम अनभिधानात्। अतः गवां धनम इत्यादि
तत्र नापाद्यम् द्रव्यवचनानाम् अन्येषां गुणवचनसादृश्यात् गुणवचनव्यवहारः भवति इति भाष्यकारस्य आशयः। सादृश्यं च उपपादितमेव कैयटेन कथं सादृश्यम् एतेषां भवति। यथा च लोके यद्धनादिना यो धनकार्यादीनि लभते स तदपेक्षया प्रधानत्वेन व्यवह्रियते तदवत्र प्राधान्येन विवक्षा भवतु इति भाष्यस्य तात्पर्यम्। यत् प्रकृत्यर्थावच्छेदके अत्र संख्यान्वयः संख्यानित्वमेव च अत्र प्राधान्यं ये प्रतिपादयन्ति तत् उचितं नास्ति। कथं तस्य अप्रकृत्यर्थत्वेन यतो यत्र संख्या प्रकृत्यर्थः नास्ति प्रकृत्यार्थान्वित इति व्युत्पत्ति विरोधात्। तो एतत् यत् तद्दशे उच्यते इति चेत् तन्न तस्य अप्रकृत्यर्थत्वेन अत्र ग्रहणो न भवति। यतो हि प्रकृत्यार्थान्वित स्वार्थबोधकत्वं प्रत्ययानाम् इति नियमः वर्तते इति व्युत्पत्ति विरोधात्। न देवं गावः धनसंख्यां कुतो नानुवर्तन्ते इत्यतः आश्रिते कथितवान्। आश्रितम् इति नाम तत्र आश्रित संख्या विशेषा च गोपुंडा धनम विशेषन्तः समुदाय से प्रीति हेतु प्रत्यायन्ति इति यत् कैर समाधानं तद्विषये कथनमस्ति। अग्रे तावत् तत्र भाष्यकारः प्रदीपकारस्य यत् कथनं वर्तते प्रत्येकम् इति अर्थात प्रत्येकं तु अपतन हेतत्व विवक्षते पुत्रा अपत्यानि इति बहुवचनं भवत्येव इति कैडस्य कथनं वर्तते। तद्विषये अत्र वदति अनया रीत्या गावः धनानि इत्यपि भवितुमर्हति। दक्षिणात्वम् इति प्रतीकमादाय अत्र कथयति। दक्षिणात्वं नाम कर्मफल समृद्धि हेतुत्वम् इत्यर्थः। कर्मफलस्य समृद्धि हेतुत्वम् अत्र दक्षिणात्वं वर्तते। तदुक्तं दक्षिणादक्षते समृद्धि कर्मणो वृद्धिं समर्थयति। दक्षिणा किमर्थं भवति? कर्मफल समृद्धि हेतुत्वाय भवति। दक्षिणा दक्षतेः समृद्धि कर्मणा वृद्धिं समर्थयति। विकल्पः स्यादिति कदाचित् द्वौ कदाचित् सर्वे इत्येवं विकल्पः स्यादित्यर्थः इत्यस्य तात्पर्यं भवति। एवं अग्रे तावत् विचार्यते यत् कदाचित् द्वौ कदाचित् सर्वे इत्येवं विकल्पः स्यात्। विकल्पः स्यात् नाम कदाचित् द्वौ कदाचित् सर्वे इति विकल्पः स्यात्। विंशति संघेति दश वर्ग द्वय संघस्यैव संघरूपैव स। विंशति संख्या इत्यस्य किं तात्पर्यम्? द्वौ दशतौ परिमाणम् अस्य इति विंशति। त्रयः दशतः परिमाणम् अस्य त्रिंशत् एवं चत्वारिंशत् एवं पञ्चशत् एतेषां समेषां विषये तत्र विचारः जातः वर्तते पूर्वमेव। तो अग्रे अत्र विंशति संख्या इति विषये अत्र वक्ति। विंशति संख्या इति यत् कथनमस्ति तस्मिन् विषये उच्यते यत् विंशति संख्या समुदित द्रव्य समुदित द्रव्य समवायिनी। विंशति संख्या समुदित द्रव्य समवायिनी न तो प्रत्येकं शुक्लाविध परिसमाप्तश्चेति द्रव्य गते लिंग संख्ये नानुवर्तते इति प्रतिपादितं कैयटेन।
तद्विषयवत् उच्यते। विंशति दशवर्गद्वयसङ्घरूपैव सा विंशतिः एवं त्रिंशदपि दशवर्गत्रयरूपैव सा एवं 30 विषये एवं सर्वत्र बोध्यते। नन्येवं त्रयः पञ्च इत्यादौ अपि एकवचनापत्तिः स्यात् तदा उच्यते त्रित्वादीनामपि प्रत्येकम् अपरिगमप्राप्तत्वात् अत्र एवं उक्तम्। तो एवं अत्र नागेशः अग्रे कथयति यत् विंशतिज्ञावित्यादौ विषये अत्र एवं पञ्चादयः इति विषये यः अत्र विचारः पैयटेन कृतः वर्तते यत् पञ्चादयस्तु नित्यं संख्येयवचनाः इति संख्येय लिंगसंख्यानुविधायिनः अर्थात एक संख्यावाचकात् एक शब्दात् दश यावत् इत्युक्ते 90 इति यावत् सर्वे संख्येय वचनाः भवन्ति संख्यावाचिनः शब्दाः इति तात्पर्यं वर्तते। अत्र विषये नागेशस्य किञ्चित् शोभनं चिन्तनं वर्तते। नागेशः कथयति अत्र वदन्ति इत्यनेन 20 शब्दात् विंशतिशब्दद्व्यादिशब्दयोः को विशेषः अत्र प्रश्नः 20शब्दद्व्यादिशब्दयोः को विशेषः यतो हि समुदितद्रव्यसमवायित्वस्य उभयत्रापि तुल्यत्वात् समुद्रव्यसमवायित्वं यथा द्विशब्दे वर्तते तथैव अत्र 20 शब्देपि वर्तते। समुद्रद्रव्यसमवायित्वस्य उभयत्रापि तुल्यत्वात् द्योतयोः इत्यादौ तेषामपि संख्यामात्रवचनतायाः दृष्टत्वाच्च तस्मात् अयम् अत्र भाष्यार्थः स्वीकरणीयः कः 20 द्व्यधादयश्च धर्मशक्ता एव धर्मधरणो अभेदाच्च व्यक्तौ कार्याणि तयोश्च भेदाभेदौ व्यक्तौ कार्याणि भवन्ति तयोश्च भेद अभेदौ भवतः 20 कदाचित् भेदेन संख्यां वदन्ति गवां 20 कदाचित् अभेदेन 20 गावः एवं रूपेण प्रयोगः भवति। एवमेव अत्रापि तथैव भवति। यदा अत्र यदा अभेदेन तदा धर्मगत संख्या वैशिष्ट्येन तयोः ततः द्रव्य प्रतीतिः भवति। कथं शब्दशक्ति स्वभावात् शब्द से तादृश अर्थे शक्ति वर्तते। यथा गावोधनम इत्यादि प्रीति हेतुत्वात् गुणगत संख्या वैशिष्ट्येन द्रव्य प्रतीतिः धन शब्दात् भवति। अत्र एवं विशेषः वर्तते यास्तु विशेषः तत्र कदाचित् स्वगत संख्या वैशिष्ट्येन प्रतीतिः भवति अन्यगत संख्या वैशिष्ट्यम् अन्यस्य कथम् इति कश्चन वदति चेत् तदा उच्यते आरोपेण भवति। आरोपेण इति गृह्णामि। द्व्यादयस्तु स्ववाच्य संख्या विशिष्ट द्रव्याभेदेन तदगत संख्या विशिष्टमेव धर्मं प्रतिपादयन्ति। धर्मनां विशेषं प्रतिपादयन्ति। शब्दशक्ति स्वभावात् न कदाचिदपि तत्र एकवचनं भवति न विंशत्यादिभ्यो बहुवचनं भवति। 20 प्रचेत प्राचान बहुवचनम् इष्टमेव द्योको इत्यादि 20 वदेव धर्मगत संख्या विशिष्ट द्रव्यस्य प्रतीतिर्भवति अतएव अत्र द्विवचनं भवति। एवं प्रतीतिरीदृश वृत्ति विषया एव इति अत्र न कुत्रापि अप्रसंग अतिप्रसंगः अर्थात् अतिव्याप्तिर्न भवति। तत्र प्रश्नः भवति न ब्राह्मणं हन्यात् इत्यादौ जातौ एकवचनं वर्तते इत्यस्यापि अयमेव अर्थः जातिगत संख्या आरोहबद्रव्यस्य प्रतीतिः अत्र भवति।
तद्गत संख्यारोपश्च विनिगमना विरहात् सर्व व्यक्तिषु भवति। अतः सकल व्यक्ति प्रतीति हो न ब्राह्मणत्या सकल व्यक्ति ब्राह्मणं न हन्यात् इत्यर्थः। जाति प्राधान्य विवक्षा च इत्यस्यापि अयमेव तात्पर्यं वर्तते। एतदेव तात्पर्यं वर्तते, भिन्नं किमपि तात्पर्यम् एतेषां नास्ति। अग्रे तावत् विचारः प्रवर्तते। अयं तर्हि विंशत्यादिषु भाववचनेषु दोषः। यदा विंशत्यादयः एते शब्दाः भाववचनानां द्रव्यवाचकाः भाववचनाः द्रव्यवाचकाः भवन्ति। यथा गोविंशतिः आनीयतां भावानयने चोदिते द्रव्यानयनं न प्राप्नोति। यदा भावना अत्र भावः शब्दः भाववचनः क्रियावचनः क्रिया अत्र क्रिया उच्यते। गोविंशतिः आनीयतां गोविंशतिः गोसमुदायः अत्र आनीतमिति क्रिया विवक्षिता भवति। तो भावानयने चोदिते द्रव्यानयनं न प्राप्नोति। नहि अस्मिन् चोदिते अन्यस्य अनुष्ठानं युक्तं नहि दण्डं छिनत्ति इत्युक्ते कश्चित् अत्र नहि दण्डं छिन्धि इत्युक्ते कश्चित् दण्डिनं छिनत्ति दण्डमेव छिनत्ति दण्डिनं न छिनत्ति इत्यत्र उच्यते नैष दोषः। इदं तावत् अयं प्रष्टव्यः। अथ इह गौः अनुबन्ध्यः अजः अग्निशोमीयः इति कथम अत्र एवं अग्रे तत्र उच्यते ये तावन् प्रष्टव्यः। अथ ये गौः अनुबन्ध्यः अजः अग्निशोमीयः इति कथम आकृत्योदितायां द्रव्ये आरम्भण आलम्भन प्रोक्षण विशरणादि क्रियाः क्रियन्ते। यतो हि यागकर्मणि यदा द्रव्यस्य हो तदा आरम्भणम् आलम्भनं प्रोक्षणं विशसनम् इत्यादि क्रियाः क्रियन्ते। गौरनुबन्ध्यः अजोऽग्निशोमीयः इत्यादि स्वस्थलेषु कथम अत्र एकत्वादिकं स्यात्। तो एवं अत्र क्रिया वर्तते। ये तावत् अम्बृष गौरनुबन्ध्यः एवं वै तत्र विचारः भवति यत् आकृतो चित्तान् द्रव्ये आरम्भण आलम्बन प्रोक्षण विसनादि क्रियाः क्रियन्ते ताः क्रियाः न स्युः संभवात्। यतो आकृतिर्नाम जातिः। तो जातेः व्यवहारः तत्र क्रिया विषये न भवति, ज्ञान विषये भवतु न तेन रूपेण। आकृतौ आरम्भणादीनां संभवः नास्ति इति कृत्वा आकृतिसह चरिते द्रव्ये अम्भरणादीनि क्रियन्ते। जात्याश्रयः द्रव्यं तत्र द्रव्ये कार्यं क्रियते, क्रियां न भवति। इदमपि एवं जातीयकमेव असंभवात् भावानयनस्य द्रव्यानयनं भविष्यति अथवा अव्यतिरेकात् भवति। अव्यतिरेक जाति तद्गतो गुणगुणिनो च तात्विक भेदा भावात् द्रव्यमेव तेन द्वारेण तास्तासु क्रियासु कथ्यते। अत्र सहस्रादयः शब्दाते प्रशोदरित्वात् अनुष्ठेतव्यः। एवं अस्तु। इत्थम् अत्र विचारः अद्य सञ्जातः। एतत् सूत्रस्यापि विचारः सम्पूर्णः सम्पद्यते, अतः अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।